सर्वेभ्यो नमो नमः। श्रृङ्खलायाः तृतीयभागे पुनः स्वागतम्। संक्षिप्तसारांशः। प्रथमभागे चित्रपद्धत्याः उत्पत्तिः, रचनाकारस्य माहात्म्यं च वर्णितः। द्वितीयभागे त्रयाणां श्लोकानां भावान्, तेषां शब्दचित्रीकृतिः च वर्णितः। अधुना अस्मिन् भागे अधिकाभिचारान् आनन्दयामः। यथा पूर्वमुक्तं सर्वे श्लोकाः अनुष्टुप् छन्दे रचिताः। चित्रपद्धतेः श्लोकः। लोकतारा कामचारा कविराज दुरावचा तारागते पादराम राजते रामपादुका। पाठकानां हिताय श्लोकस्य अर्थः आङ्ग्लभाषायाम् अधः दत्तः। श्लोकस्य शब्दचित्रम् अर्धभ्रमणम्। प्रत्येकपदस्य अक्षराणां विभक्तसारिणीं दर्शिता। श्लोकपदानि द्विधा पठितुं शक्यन्ते। एकस्तम्भात् अष्टस्तम्भपर्यन्तं समरेखरूपेण, लम्भवत् स्तम्भः एकः तः चतुर्थः पर्यन्तम् अधः, स्तम्भः अष्टः तः पञ्चपर्यन्तं लम्भवत् ऊर्ध्वं च, यथा बाणाः। श्लोकस्य शब्दचित्रम् अर्धभ्रमणम्। नामानुसारं स्तम्भान् एकः तः अष्टपर्यन्तम् XX स्कम्भेन लम्भवत अर्धं परिभ्रमन्तु। तदनन्तरं नवनिर्मितस्तम्भान् YY स्कम्भेन पुनः अर्धं परिभ्रमन्तु। अधुना श्लोकं भिन्नरूपेण यथा अधः पठितुं शक्यन्ते। पङ्क्तयः ABCD वामतः दक्षिणपर्यन्तम् अनुसरेण, पङ्क्तयः EFGH दक्षिणतः वामतपर्यन्तम् अनुसरेण, स्तम्भाः 1 2 3 4 लम्भवत् अधः अनुसरेण, स्तम्भाः 8 7 6 5 लम्भवत् उपरि अनुसरेण। एतत् तृतीयभागं चित्रमुद्रां द्रष्टुं सर्वेभ्यः धन्यवादः। उत्कृष्टः खलु? एतावता गुप्तसूचनाया 11 क्षणे रचितप्रत्येकश्लोकः। निश्चयेन भवन्तः ममैव विस्मिताः। अतीते एतादृशाः विद्वांसः प्राप्य वयं सौभाग्यशालिनः स्म। सम्मानरूपेण अस्माभिः तेषां साहित्याः पठित्वा संरक्षितव्याः। अग्रिमभागपर्यन्तम् आनन्दं लभध्वे। धन्यवादः।